कवीन्द्राणां चेतः कमलवनबालाटपरुचिं भजन्ते ये सन्तः कतिचित् अरुणामेव भवति विरिञ्चिः प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिः वाग्भिः विदधति सता रञ्जनमणि। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरं। सर्वेभ्यः नमस्काराः। शुभ सायं। अद्य पञ्चमाङ्कः तथा अन्तिमाङ्कस्य विषये पञ्चमाङ्कः आरप्स्यते। साक्षात् तद् नाटकस्य आरम्भात् पूर्वं किञ्चित् पञ्चमाङ्कस्य संक्षेपेण कथां वदामि। पूर्वं याः घटनाः प्रवृत्ताः तेषां समर्पकरूपेण उत्तरं कविना अत्र दीयते। आरम्भे अङ्कस्य आरम्भे प्रवेशकः अस्ति। प्रवेशकः प्रायः नीचपात्रयोः द्वारा चेटी, प्रतिहारी, उद्यानपालिका एवम् एतादृशपात्रद्वारा वृत्तानां वर्तिष्यमानानां घटनानां विषये इट्स् एन् इंटरलूड। पूर्वं यत् प्रवृत्तम् अग्रे यद् प्रवर्तमानम् अस्ति तयोः मध्ये सेतुः इव। तत्र उद्यानपालिका मधुकरिका इति अस्ति, साहसकः इति सः अपि एकः परिजनेषु अन्यतमः। तयोः सम्भाषणेन बहुविषयाः ज्ञायन्ते। यथा वीरसेनः कः? अग्निमित्रस्य सेनाप्रमुखः। तस्य मार्गदर्शनेन विदर्भराजः इत्युक्ते यज्ञसेनः वशीकृतः। सः तस्य दायादं माधवसेनं बन्धने स्थापितवान् आसीत्। प्रथमाङ्के महाराजः सन्देशं प्रेषयति माधवसेनः मुच्यताम् इति। तस्य परिणामः फलम् अत्र ज्ञायते। माधवसेनः बन्धनात् मुक्तः इति वार्ता श्रूयते। अनन्तरं सः अनेक उपायनानि अतीव सन्तुष्टः कृतज्ञतापूर्वकम् अग्निमित्राय अनेक उपायनानि प्रेषितवान्। तत्र शिल्प केचन कलाभिज्ञाः जनाः अपि आसन्। तत्र द्वे यदा आस्थानं प्रविशतः ते मालविकां तथा परिव्राजिकां तयोः प्रत्यभिज्ञानं दे ऐडेण्टिफै देम् तथा भवति। एतन्मध्ये अशोकवृक्षः पुष्पितः इति ज्ञात्वा धारिणी देवी अतीव सन्तुष्टा अस्ति। सा महाराजेन सह तत्र गत्वा वृक्षस्य सम्माननं कर्तुं सा सिद्धा भवति। अनन्तरं सा परिव्राजिकं सा उक्तवती खलु मालविकां, यदि 5 रात्रेषु अशोकवृक्षः पुष्पितः भवति तदा भवत्याः अभिलाषपूरणं करोमि इति प्रतिवचनं दत्तवती। तदनुगुणं सा जानाति मालविकायाः मनसि किम् अस्ति इति, अग्निमित्रस्य विषये प्रीतिः अनुरागः अस्ति इति। अतः तयोः विवाहं कारयितुं सा उद्युक्ता अस्ति। परिव्राजिकां सूचयति मालविकां विवाहनेपथ्यैः, नेपथ्य इत्युक्ते भूषणैः, विवाहयोग्य विवाहोचितभूषणैः अशोकवनं प्रमदवनं सा आनेतव्या इति सूचयति। अनन्तरं राजकीयदृष्ट्यापि अत्र अनेके विषयाः सन्ति। अग्निमित्रस्य पिता पुष्यमित्रः, एतत् इतिहासेपि एतस्य उल्लेखः अस्ति। कालिदासः अपि तत् वक्तुम् इच्छति।
पुष्यमित्रशुङ्गः सः अश्वमेधयागं कृतवान्। तदर्थं सः यागाश्वं सः मोचितवान्। यागाश्वेन सह पौत्रं वसुमित्रः अग्निमित्रस्य पुत्रः। सः यज्ञाश्वस्य रक्षणार्थं सः प्रेषितवान् आसीत्। इदानीं सः यज्ञाश्वः अपि अत्यन्त यशस्वी भूत्वा पुनरागतः। इत्युक्ते यज्ञाश्वस्य पुनरागमनेन सर्वम् इदानीम् अश्वमेधयागसिद्धता तत्सर्वं सूच्यते। अन्यत् किं, मालविका अग्निमित्रयोः विवाहः सम्पन्नः भविष्यति। सुखान्त्येन नाटकं समाप्यते। तथैव यद्यद् आरब्धं तस्य सर्वम् अन्त्यमत्र सुखान्त्यमत्र पश्यामः। अत्रापि कवेः दृश्यकौशलं तादृश बहु विषयाः अत्र ज्ञायन्ते। अस्तु, तत्र मालविकायाः पूर्ववृत्तान्तः, सा अपि राजकुमारी, एतादृशविषयाः अपि ज्ञायन्ते अत्र। अस्तु, पञ्चमोऽङ्कः। एषः प्रवेशकः ततः प्रविशति उद्यानपालिका। एतत् किम् एवम् अस्ति, पूर्वतन अङ्के अन्ते अशोकः पुष्पितः इति नेपथ्ये ध्वनिः श्रुता। इदानीम् उद्यानपालिका प्रविशति। तदा मालविका उक्तवती तस्याः पृष्ठतः आवामपि गच्छावः इति बकुलावलिकाम् उक्तवती। इदानीं साक्षात् सा उद्यानपालिका रङ्गमञ्चे सा अस्ति। उपक्षिप्तो मया कृतसत्कारविधेः तपनीया शोकस्य भित्तिबन्धः। प्रायः अत्र कृतसत्कारविधेः तपनीया शोकस्य इति पदेन एषा वार्ता अशोकवृक्षे मुकुलानि सन्ति इति वार्ता धारिणी देवी श्रुतवती। अनन्तरं सा आदिष्टवती। भित्तिबन्धः इति अस्ति, पाठान्तरे वेदिकाबन्धः इत्यपि अस्ति। तत्र किं भवति, इदानीम् अशोकवृक्षः यथा एकस्याः तरुण्याः विवाहसिद्धता भवति अथवा दोहदसिद्धता भवति, सत्यं विवाह न दोहदसिद्धता भवति, तथैव अत्र वृक्षं परितः तत्सर्वं शुद्धीकृत्य तत्र रङ्गवल्यः रचयन्ते। अनन्तरं पुष्पाणि फलानि तत्सर्वं तत्र सम्पूर्ण अलङ्कारः क्रियते। तत्र वेदिका इत्युक्ते रैस्ड् प्लाट्फार्म्, तत्सर्वं तत्र सत्कारविधिः अनेन एतादृश उद्यानपालिकया तत्र सम्मार्जनं रङ्गवल्ली रचनादिकार्याणि समर्पकतया कृतानि इति तत् सूच्यते। भित्तिबन्धः, भित्तिः वा भवतु वेदिका वा भवतु, भित्तिबन्धः उपक्षिप्तः मया कृतः निर्मितः। भित्तिबन्धः निर्मितः, स स्वगतं वदति, प्रेक्षकाः जानन्ति एतेन। यावदनुष्ठितनियोगम् आत्मानं देव्यै निवेदयामि। अनुष्ठितनियोगं, नियोग इत्युक्ते आज्ञा, देव्याः यद् आज्ञा आसीत् तद् अनुष्ठितम् इति देव्यै निवेदयामि। अहं गत्वा इदानीं सर्वं समर्पकतया कृतम् इति निवेदयामि। अहो दैवस्य अनुकम्पनीया मालविका। तस्याः मालविका विषये दिष्ट्या इत्युक्ते भाग्यवशात् एतावत् पर्यन्तं मालविकायाः अपि अत्यन्त दुःखकरदिनानि आसन्। एतेन प्रसङ्गेन अशोकवृक्षस्य पुष्पप्रसङ्गेन पुष्पव्याजेन अनुकम्पनीया, दैवस्य अनुकम्पनीया, भाग्यस्य भागधेयस्य विधिः इदानीम् अनुकूलकरी अस्ति इति वदति। तस्यां तथा चण्डिका देवी अनेन अशोककुसुमवृत्तान्तेन प्रसादसुमुखी भविष्यति। पूर्वं धारिणी देवी अतीव, चण्डिका इत्युक्ते क्रुद्धा, सा तु अतीव क्रुद्धा आसीत्। तस्याः कोपः कथं ज्ञायते, सा मालविकां बकुलावलिकां च तत्र सारभाण्डगृहे निक्षिप्तवती। एतेन एव तस्याः कोपस्य तीक्ष्णता ज्ञायते।
अतः तथा चण्डिका देव्या देवी अनेन अशोककुसुमवृत्तान्तेन देवी धारिणी अनेन अशोककुसुमवृत्तान्तेन एतेन सा एतद् जानाति इदानीं पुष्पः पल्लवितः इति अतः प्रसादसुमुखी भविष्यति। प्रसाद इति अनेन प्रसन्ना भवति, सुमुखी सा सुन्दरी एव, अतः यदा मुखं प्रसन्नं भवति सुन्दरी दृश्यते एव, प्रसादसुमुखी भविष्यति। क्वनु खलु भवेत् देवी? इदानीं देव्याः यद्यपि वार्ता प्रापणीया तथापि सा झटिति साक्षात् यत्र कुत्रापि गन्तुं न शक्नोति, अतः कुत्र वा भवति देवी इति एवमेव मनसि पृच्छति। तदा तत्र किञ्चित् तत्र एकपदं नास्ति, अत्र विलोक्य विलोक्य इति अस्ति। एतत् सर्वं तत्र रङ्गमञ्चे सा यत् कार्यं करोति विलोक्य इत्युक्ते तत्रैव सा किञ्चित् पश्यति, अहो एष देवी परिजनाभ्यन्तरः कामपि जतुमुद्रा लाञ्छितां मञ्जूषां करे गृहीत्वा कुब्जः सारसकः चतुश्शालायाः निष्क्रमति, प्रक्ष्यामि तावदेनं। तावति काले सा सारसक इति सः अन्तःपुर परिजनेषु अन्यतरः, तत्र देवी परिजन अभ्यन्तरः, अभ्यन्तरः इत्युक्ते विश्वासार्हः इति, सामान्यः न, किञ्चित् देव्याः तस्मिन् अतीव विश्वासः अस्ति। एषः देवी परिजनाभ्यन्तरः ये सारसकः कामपि जतुमुद्रा लाञ्छितां मञ्जूषां करे गृहीत्वा, सारसकस्य हस्ते किम् अस्ति? जतुमुद्रा, जतु इत्युक्ते लाक्षा, लैक्, जतुमुद्रा लाञ्छितां मञ्जूषां, मञ्जूषा इस् ए पेटिका बाक्स् that has been sealed with this red lac. Usually तदेव उपयुज्यते खलु मुद्रां कर्तुं। जतुमुद्रा लाञ्छितां मञ्जूषाम् तस्य हस्ते एका पेटिका अस्ति, करे गृहीत्वा कुब्जः, कुब्जः इत्युक्ते हञ्च् बैक्, उन्नतपृष्ठः। यदा पृष्ठभागे एतत् पृष्ठभागः उन्नतः भवति तदा कुब्जः इति, कुब्जः कुब्जा मन्थरा आसीत् खलु रामायणे, तथा कुब्जः। सारसकः, तस्य नाम सारसकः, चतुश्शालायाः निष्क्रमति। चतुश्शाला इत्युक्ते इट्स् अ क्वाड्राङ्गल्, तत्र कन्नडभाषया तोट्टिमने इति वदामः। मध्ये एतद् प्रदेशः भवति, तस्य चतुर्षु भागेषु अपि कक्षाः भवन्ति, तादृशः चतुश्शाला। भिन्न भिन्न इदानीम् अस्मिन् नाटके राजप्रासादस्य विविध भागानां परिचयः अपि भवति। सङ्गीतशाला अभवत्, अनन्तरं प्रमदवनं, समुद्रगृहम्, अन्यत् किं सारभाण्डगृहम्, अस्मिन् अङ्के अपि अत्र अन्यदपि अस्ति, मङ्गलगृहम् इति, चतुश्शाला, एतादृश एते भागाः भवन्ति। सारसकः चतुश्शालायाः निष्क्रमति, ततः बहिः आगच्छन् अस्ति। प्रक्ष्यामि तावदेनं, तमेव पृच्छामि। ततः प्रविशति, यथा निर्दिष्टः कुब्जः, तस्य प्रवेशः भवति। उद्यानपालिका उपसृत्य तस्य समीपं गच्छति। सारसका, कुत्र प्रस्थितोऽसि? कुत्र गच्छति इति पृच्छति। कुत्र प्रस्थितः असि? भवतः गमनं कस्यां दिशि? कुत्र प्रस्थितः असि? सारसकः वदति, मधुकरिके विद्यापारगाणाम् अनुष्ठितानां ब्राह्मणानाम् इयं नित्यदक्षिणा मासिका दातव्या, ताम् आर्यपुरोहितस्य हस्तं प्रापयितुम्। मधुकरिके इति उद्यानपालिकायाः नाम। विद्यापारगाणां, विद्यापारगाः इत्युक्ते तत्रापि विद्याभरितानाम् इति पाठान्तरे अस्ति।
विद्यापारगाः इत्युक्ते वेदाङ्गेषु अधीत वेदाङ्गाः तेषां ब्राह्मणानाम् इयं नित्यदक्षिणा नित्यभोजनम् एतादृश दानानि भवन्ति स्म तदा बहुषु प्रसंगेषु भवति स्म। अतः मासिका दातव्या। मासिका इत्युक्ते मासे एकवारं सम्पूर्ण मासं यावत् तेषां तद् उपयोगाय भवति तादृशी दक्षिणा दीयते स्म। अतः नित्यदक्षिणा मासिका दातव्या। ताम् आर्यपुरोहितस्य हस्तं प्रापयितुं, ताम् इत्युक्ते दक्षिणाम् आर्यपुरोहितस्य राजपुरोहितः अस्ति, स एव एतत् सर्वं पश्यति। अतः तस्य हस्ते दातुं, हस्तं प्रापयितुम् एषः सारसिकः गच्छन् अस्ति। अतः वदति, मधुकरिका पृच्छति पुनः, किं निमित्तं, किं कारणं, किमर्थं, कः विशेषः इति पृच्छति। तदा सः वदति, यतः प्रवृत्ति इत्यपि अस्ति अत्र, ततः प्रवृत्ति, यतः ततः इति अस्ति, कुत्रचित् यदा प्रवृत्ति तदा प्रवृत्ति एवमपि अस्ति। एवमेव पाठान्तराणि बहूनि सन्ति। अतः मम पुस्तके अनन्तरम् अत्र यदस्ति तद् वदामि। यतः प्रवृत्ति श्रुतं सेनापतिना यज्ञतुरगरक्षणे नियुक्तो भर्तृदारको वसुमित्र इति, ततः प्रवृत्ति तस्यायुषो निमित्तम् 18 सुवर्णपरिमाणां दक्षिणां देवी दक्षिणीयैः इत्यपि अस्ति, दक्षिण्यैः परिग्राहयति। यतः प्रवृत्ति श्रुतं सेनापतिना, एकैकं पुनः वदामि, यतः प्रवृत्ति अथवा यदा प्रवृत्ति श्रुतं, धारिण्या श्रुतं, किमिति, सेनापतिना यज्ञतुरगरक्षणे नियुक्तः भर्तृदारकः वसुमित्रः इति। वसुमित्रः धारिण्याः पुत्रः। सः पितामहेन यज्ञतुरगरक्षणार्थं, यज्ञ अश्वमेधयज्ञ, तुरग इत्युक्ते अश्वः, तद् रक्षणार्थं, यज्ञाश्वस्य रक्षणार्थं नियुक्तः। सेनापतिः इत्युक्ते पुष्यमित्रस्य, अत्र पुष्यमित्रः एव। यतः सः मौर्य साम्राज्ये सः सेनापतिः आसीत्। अन्तिम मौर्यराजं बृहद्रथं सः भ्रष्टः आसीत्। तम् एषः तस्य हननं कृत्वा एषः एव राज्यं स्वीकरोति। किन्तु सः समर्थः सेनापतिः आसीत् इति कारणेन स एव तद् एकविधं टैटल् इव, सेनापतिः इत्येव तस्य एतद् भवति नाम। सेनापतिना पुष्यमित्रेण यज्ञतुरगरक्षणे नियुक्तः is appointed, has been given that responsibility. भर्तृदारकः, भर्ता इति अग्निमित्रः, अग्निमित्रस्य पुत्रः वसुमित्रः इति। इदानीं धारिणी एतत् जानाति। अतः ततः प्रवृत्ति, तदा प्रवृत्ति, यदा एषा पुत्रः यज्ञाश्वस्य रक्षणार्थं गतवान् इति जानाति, तदारभ्य तस्य आयुषो निमित्तं, तस्य आयुषः वर्धनार्थं 18 सुवर्णपरिमाणाम्, 18 इत्यपि अस्ति, कुत्रचित् निष्कशतम् इति अस्ति। निष्कशत इत्युक्ते 108 गोल्ड् काइन्स् भवति। अत्र 18 सुवर्णपरिमाणां दक्षिणां देवी दक्षिण्यैः परिग्राहयति। दक्षिण्यैः इत्युक्ते दक्षिणार्हाः, ये दक्षिणां स्वीकर्तुम् अर्हाः। पूर्वमुक्तं खलु वेदपारगाः इति, वेदाङ्गेषु ये परिणताः तेभ्यः दीयते। परिग्राहयति तद् निच् एवं प्रेरणार्थके अस्ति, इत्युक्ते तैः एतत् स्वीक्रियते इति। अत्र किञ्चित् अश्वमेधयज्ञस्य विषये वक्तुम् इच्छामि।
एतद् इतिहास एतद् चारित्रिकघटना एव। यज्ञं महाराजानाम् अत्यन्त तत्रापि क्षत्रियाणाम् अत्यन्त प्रधान यज्ञं भवति। तत्र वाजपेय, सौत्रामणि, राजसूय, अश्वमेध एवं 4 यज्ञानि भवन्ति। तत्र अन्तिमं तथा अत्यन्त श्रेष्ठम् अश्वमेधं भवति। And it has a very this Ashwamedha Yajna has a lot of importance and significance. It was performed only by a king, hence it's also called as Raja Yajna, and by a king who claimed for himself the title and position of a supreme or universal sovereignty. So this about this Ashwamedha Yajna, you can find out many very beautiful things are there. Ashwamedha Yajnasya avadhihi ekvarsham ityukte प्रारंभे अतीव समर्पक विधि विधानैः यजमानः यः यज्ञं कर्तुम् इच्छति सः पत्न्या सह एत वेदिका सर्वं रच्यते। अनन्तरं तत्र यज्ञाश्वस्य चयनेपि there are so many criteria. The horse has to be from a very noble steed, and it should be pure white with 1 ear with a black mark or something, very healthy, powerful and all. This Ashwa always symbolizes time in Vedic times, maybe because of its speed. Though other animals were there, this was the domesticated animal, the fastest running domesticated animal, which was used for many purposes. So this was associated with the time. And Ashwamedha Yajne, Yajnashvasya Atyanta Gauravadharaihi Tat Pujam Sarvam Krutva Tasya Mochanam Bhavati Sma. The horse was let free, and not just alone. It was accompanied by 100 great warriors, because if and the horse was free to go, but free to go means there was some proper way where it went, and whichever kingdom this horse went, the king of that province or kingdom, either he has to honor this horse or he had to fight. That used to happen. And even these warriors who accompanied the horse, they used to fight. Ultimately, if he is defeated, usually that used to happen. Evameva ekavarshaparyantam yajnashvena sarvatra sancharam krutva evam yashasvi bhuya punaha prati rajyam prati agacchati sma. And this Ashwamedha Yajna, it also, see, it's a very big event. Now we have Olympics. There are so many such events which provide actually business for so many types of people. Atra yajna vedika nirmanartham shilpinaha avashyakaha, the carpenters, takshakaha avashyakaha, anantaram pushpakaraha, farmers, krishikaha, shilpinaha, kalakaraha api tatra, maybe throughout the year that place, the Yajamana and his Patni, they used to, so many rituals were happening there. Though the Ashwa was let free, there the year-long celebration. Ataha tatra prayaha sayankale Sangita, Nritya, etadrisha karyakramaha bhavanti sma, tadartham kalakaraha, sarvesham bhojana vyavastha bhavati sma, tadartham pachakaha, sa dhana davasa dhanyanam vitaranartham tatra krishikanam avashyakata bhavati sma. So this yajna provided the livelihood for lakhs of people, and this was a major, the brahmananam dakshina bhavati sma. Evam sarvavidha jananam api yajnena prayojanam bhavati sma. So it was a major event. Even now we see, if any such a national or international event is held, the preparations
and lot of so many people are benefited. Why one marriage means so many people are given an opportunity, and that is a livelihood for them. So this Ashwamedha has been a very, very famous yajna. And Pushyamitra Shunga had performed this, even that has been that inscribed. And recently, I think this was performed by Rana Savai Jai Singh of Ajmer. Recently means not very recently, that is the last this thing that we come to know. So finally, the Yajnashva would return, and this would be worshipped and welcomed. And at the end, so this yajna, they say sacrifice, maybe symbolically they used to do something. There are so many contradicting factors about this, that sacrifice of this Ashva. But this was done for a very good purpose. And so in this connection, all the kings and everybody used to attend later. ये सर्वे पराजिताः इति न ते अश्वं सम्मानितवन्तः ते सर्वे राजानः पुनः यज्ञस्य अन्ते यदा अश्वः अपि पुनरागच्छति सर्वे आगच्छन्ति स्म सर्वेषाम् उपायनानि the exchange of gifts and other things, so many things were happening. So this was a very great event of those days. अतः अत्र अस्माकं वसुमित्रः यज्ञरक्षणार्थं गतवान् अस्ति. तस्य आयुषो निमित्तम् एषा धारिणी माता, तस्याः मनसि पुत्रवात्सल्यम् अस्ति. पुत्रस्य किमपि तस्य अस्मिन् दिग्विजये एतत् निर्विघ्नं भवतु इति ब्राह्मणानां दक्षिणा ददाति स्म. एतेन संतृप्ताः आशीर्भिः अनुगृह्णन्ति. That's a belief, and that used to happen. So for everything good, ye dakshinarhaha, worthy people, when they give and when they speak good words about, when they bless, it used to happen. So ataha esha dharini devi rajapurohitam prati दक्षिणां प्रेषितवती अन्येभ्यः दातुं. कारणं वदति सारसकः किमर्थं दक्षिणा दीयते इति. मधुरिका उच्यते, मधुकरिका उच्यते, युज्यते. अतः क्व देवी, कुत्र अस्ति? स युज्यते इत्युक्ते साधु एव, सत्यं करणीयमेव इति. क्व देवी, कुत्र अस्ति देवी? सारसकः वदति मङ्गलगृहे आसनस्था विदर्भ विषयाद् भ्रात्रा. अत्र दीर्घः नास्ति. मङ्गलगृहे गृह आसनस्था, गृहे इत्येव तत्र सन्धिः. मङ्गलगृहे आसनस्था विदर्भ विषयाद् भ्रात्रा वीरसेनेन प्रेषितं लिपिकारैः वाच्यमानं लेखपत्रं शृणोति. सा कुत्र अस्ति? Mangalagriha. Mangalagriha, probably it's a sacred hall, and also this is a place where they receive, it's like a Prathamam atraiva sarvesham swagatam bhavati. Tadeva Mangalagriham, the place where everybody is greeted. First they meet the king or the queen here, and then later, according to their needs, they will go to other departments. So Mangalagrihe asanastha Vidarbha Vishayat Bhratra Veerasenena. Vidarbha Vishayat Tatra Vidarbha Vishaya ityukte Desha iti. Deshaha iti. Vishayat ityukte Deshat. Vidarbha Deshat Bhratra Veerasenena Preshitam. Tasyaha Bhrata Veerasenah. Sakshat Bhrata iti nasti. Somewhere it is mentioned as he was also a cousin brother. Veerasenena Preshitam Lipikaraihi Vachyamanam Lekapatram Shrunoti. Lipikaraha, they are the writers or scribes or clerk. Lipikaraihi Vachyamanam te patantaha santi Lekapatram. Tat patram Veerasenah Preshitavan asti
तत्पत्रं लिपिकारैः वाच्यमानम् अस्ति, ते पठन्तः सन्ति, तत् शृणोति धारिणी देवी तत्र उपविश्य एतां वार्तां विदर्भदेशात् आगतां वार्तां शृणोति इति सारसकः वदति। एतयोः सम्भाषणेन प्रथमं तेषां सहजतया कुतूहलस्वभावः भवति। अत्र राजपरिवारे किं किं भवति इति एतत् सामान्ये सर्वत्र एवमेव। कर्मकराणां गृहस्य सदस्यानां सर्वे विषयाः ज्ञायन्ते तैः। तथैव अत्र कः पुनर्विदर्भराजवृत्तान्तः, किं सञ्जातं, कः पुनः विदर्भराजवृत्तान्त इति उक्तवान्, किञ्चित् वदतु विस्तरेण इति पृच्छति। एतद् अस्माभिरपि ज्ञायते किं किं प्रवृत्तम् इति। अतः वशीकृतः किल वीरसेनप्रमुखैः भर्तुर्विजयदण्डैः विदर्भनाथः। वशीकृतः कः? विदर्भनाथः। विदर्भनाथः यज्ञसेनः, सः वशीकृतः इत्युक्ते इदानीं बन्धीभूतः। केन? वीरसेनप्रमुखैः। वीरसेनः एव प्रधानसेनानी आसीत्। प्रमुखैः तेन सह अनेके गताः साहाय्यार्थं। वीरसेनप्रमुखैः भर्तुः विजयदण्डैः। विजयदण्ड इत्युक्ते दण्डचक्र, विजयदण्डादि, these are all the conquering armies. तस्य सैन्यस्य सैन्येन इति। भर्तुः इत्युक्ते अग्निमित्रस्य, विजयदण्डैः विदर्भनाथः वशीकृतः। अनन्तरं किं जातं? मोचितो अस्य दायादः माधवसेनः। पूर्वं सः बन्धने आसीत्। प्रथमाङ्के एव तस्य विषयः आगतः, पत्रम् आगतम्। अनन्तरम् एषः मुच्यताम् इति पुनः सन्देशं प्रेषितवान् आसीत् अग्निमित्रः। अतः मोचितः अस्य दायादः माधवसेनः। माधवसेनः यज्ञसेनस्य दायादः। यथा पाण्डवकौरवाः भवन्ति तथैव यज्ञसेन माधवसेनः सेनयोः। तथा राज्यविषये सर्वदा परस्परं कलहः भवति स्म। सः कस्मिंश्चित् प्रसङ्गे माधवसेनं बन्दीकृत्वा कारागृहे सः स्थापितवान् आसीत्। माधवसेनः अग्निमित्रस्य मित्रमपि। अनन्तरं तयोः मध्ये एवं एषः समय अग्रीमेण्ट् माधवसेनः उक्तवान्, स्वसारं भगिनीम् अग्निमित्राय ददामि। राजकीय एतद् सम्बन्ध, राजकीय उभयोः एतद् मध्ये, राज्ययोः मध्ये तादृश सम्बन्ध विवाहः भवन्ति स्म। अतः माधवसेनः अपि मोचितः इति वार्ता आगता। तेन इत्युक्ते माधवसेनः इदानीं बन्धनात् मोचितः। अनन्तरं तस्यापि अस्ति सर्वं, तस्य राज्यं सर्वम् अस्ति। तेन हि महासाराणि, साराणि इत्युक्ते श्रेष्ठानि अनर्घ्यानि, रत्नवाहनानि, रत्नानि वाहनानि, रत्नवाहनानि वाहने एव रत्नम् इति अपि शक्यते, अथवा रत्नानि वाहनानि एवमेव अतीव श्रेष्ठवस्तूनि। अनन्तरं शिल्पिदारिका भूयिष्ठं परिजनं। शिल्पिदारिका इत्युक्ते ये कलाभिज्ञाः, तत् पद्धतिः आसीत् तेषु दिनेषु। यः इदानीम् अश्वमेध यज्ञप्रसङ्गेपि यदा ते आगच्छन्ति, सर्वे राजानः स्वस्वराज्ये यदा अश्वः आगच्छति तदा अनेकविधैः रत्नाभरणैः, तत्र कनकं भवति, सुवर्णनाण्यानि भवन्ति स्म, धवसधान्यानि सर्वं एतद् गौरवरूपेण तैः दीयते स्म। एवमेव एषः माधवसेनः सः बन्धनात् मोचितः इति कारणेन स्वस्य कृतज्ञतां प्रकटयितुं अनर्घरत्नानि वाहनानि
शिल्पिदारिका स्त्रिय युवतयः तरुण्यः ये शिल्पकलायां निष्णाताः शिल्पिदारिका भूयिष्ठं परिजनं retinue many attendants who are well versed in music, dance and other forms of art cha upayani kritya he has gifted this to Agnimitra upayani kritya upayana rupena preshayitva दूतः भर्तुः सकाशं प्रेषितः रत्नवाहनानि शिल्पिदारिका भूयिष्ठं परिजनं च उपायनीकृत्य दूतः भर्तुः सकाशं प्रेषितः अग्निमित्रस्य सकाशम् अग्निमित्राय एतत् सर्वं प्रेषितम् इति वदति श्वः किल भर्तारं द्रक्ष्यति इति श्वः अग्रिमदिने सः माधवसेनः साक्षात् आगत्य तस्य आगमनात् पूर्वमेव सः एतत् सर्वं प्रेषितवान् अस्ति अग्रिमदिने सः साक्षात् अग्निमित्रं द्रष्टुम् आगच्छति इति एतावन्ति वाक्यानि सारसकः मधुरिकां वदति मधुरिका गच्छ अनुतिष्ठात्मनो नियोगं यदा सर्वं कथनस्य यदा समाप्तिः भवति तदा एवमेव किमर्थं मम एतत् सर्वम् एवं भवति वाक्यं नो चेत् भवान् भवतः कार्यं करोतु अहमपि मम कार्यं करोमि एवमेव भवति गच्छ अनुतिष्ठ आत्मनो नियोगम् अस्तु सारसकं वदति भवान् गच्छतु भवतः किमपि आज्ञा अस्ति खलु देवस्य अथवा दारिण्याः तत् करोतु अहमपि देवीं प्रेक्षिष्ये ममापि कार्यम् अस्ति अहं धारिणी देवीं द्रष्टुं गच्छामि इति द्वावपि निष्क्रान्तौ अत्र प्रवेशकः समाप्यते अग्रे साक्षात् किं भवति इति पश्यामः ततः प्रविशति प्रतिहारी प्रतिहारी एषा जयसेना इति द्वारपालिका प्रतिहारी आज्ञप्तास्मि देव्या विज्ञापय आर्यपुत्रम् इच्छामि आर्यपुत्रेण सह अशोकवृक्षप्रसूनलक्ष्मीं प्रत्यक्षीकर्तुम् इति सा देव्या धारिण्या आज्ञापिता आज्ञप्ता अस्ति किम् इति आर्यपुत्रं विज्ञापय महाराजं गत्वा मम एतद् सन्देशं प्रापयतु इच्छामि आर्यपुत्रेण सह अशोकवृक्षप्रसूनलक्ष्मीं प्रत्यक्षीकर्तुम् इति दिस् यू कैन पुट इट इन कोटेशन मार्क्स सा वदति आर्यपुत्रं विज्ञापय आर्यपुत्रेण सह अहम् अशोकवृक्षप्रसूनलक्ष्मीं प्रत्यक्षीकर्तुम् इच्छामि इति धारिणी प्रेषयति इदानीम् अशोकपुष्पः पल्लवितः अस्ति प्रसून इत्युक्ते कुसुमलक्ष्मीं तत् पुष्पशोभाम् अथवा तत् पुष्पसौन्दर्यं द्रष्टुम् अहम् इदानीं यदा पुष्पः पल्लवितः अस्ति अहम् आर्यपुत्रेण सह गन्तुं that's a ritual actually a very big festival I think अतः सा एकाकिनी न गच्छति आर्यपुत्रेण सह एव तत्र गन्तुम् इच्छामि तद् सन्देशं प्रापयतु इति प्रत्यक्षीकर्तुम् इति साक्षात् तत्र गन्तुम् इति यावत् धर्मासनगतं देवं प्रतिपालयामि धर्मासनगतः धर्मासन तत्र सः राज्यव्यवहारे सः व्यापृतः राजकार्ये यदा अस्ति ततः तस्य न्यायासनम् इति वक्तुं शक्यते न्यायासने स्थितः अस्ति महाराजः तत्र देवं प्रतिपालयामि इत्युक्ते I will wait upon यतः यद्यपि एतत्तु धारिण्याः सन्देशः सः यदा राजकार्ये अस्ति सा एतद् एवमेव साक्षात् तत्र गत्वा धारिण्याः सन्देशं प्रापयितुं न इच्छति तद् योग्यमपि नास्ति अतः सूक्तसमयस्य प्रतीक्षां कृत्वा अहमपि सन्देशं प्रापयामि इति परिक्रामति
अग्रे वैतालिकौ पुनः अत्र यदा एते वैतालिकाः ते स्तुतिपाठकाः ते अपि संस्कृतं जानन्ति सामान्यतः तेषां भाषा तादृशी सुसंस्कृता न भवति तादृशी इत्युक्ते तेषां वर्णनादिकं तथा यथा काली यथा महाराजस्य भवति तथा न भवति किन्तु ते किं कुर्वन्ति पूर्वमपि भोजनसमयः मध्याह्नः जातः इति तदा सर्वं सूर्यस्य वर्णनं कृत्वा तेन सह महाराजस्य अपि स्तुतिं कृत्वा समयं सूचयन्ति तथैव अत्रापि द्वौ वैतालिकौ महाराजस्य विदर्भदेशस्योपरि महाराजस्य विजयं वर्णयित्वा श्लोकद्वयं वदतः प्रथमः प्रायः द्वावपि मिलित्वा वदन्ति एतद् वाक्यम् अथवा एकः एव दिष्ट्या दण्डेनैव अरिशिरस्सु वर्तते देवः अरिशिरस्सु शत्रुः इत्युक्ते यज्ञसेनः दण्डेन एव दण्डः इत्युक्ते केवलं शासनेन एव देवः अरिशिरस्सु वर्तते इट्स् not a very like a slang अतीव उत्तम वर्णनम् इति न अरिशिरस्सु एतद् शत्रुं पराजितवान् इति सारांशः तात्पर्यम् अनन्तरम् एषः वदति परभृतकलव्याहारेषु त्वमात्तरतिर्मधुं नयसि विदिशातीरोद्यानेष्वनङ्ग इवाङ्गवान् विजयकरिणामालानाङ्कैरुपोढबलस्य ते वरद वरदारोधो वृक्षैः सहावनतो रिपुः परभृतकलव्याहारेषु त्वम् आत्तरतिर्मधुं नयसि विदिशातीरोद्यानेष्वनङ्ग इवाङ्गवान् विजयकरिणामालानाङ्कैरुपोढबलस्य ते वरद वरदारोधो वृक्षैः सहावनतो रिपुः अत्र हरिणी छन्दः प्रायः अत्र स्थगयामः अहम् उक्तवती किञ्चित् अद्य आरभ्य भवताम् एतद् वेबिनार् विषये कालिदास विषये अग्निकालं नाटकस्य विषये किञ्चित् वा परस्पर एष वार्तालापः भवतु इति अश्वमेधस्य मॉडर्न डे एन्युअल फिल्म फेस्टिवल इट्स अ ग्रेट ऑपर्चुनिटी इति रीति भगिनी वदति सत्यम् एतादृश न अनन्तरं वयं चिन्तयामः एतत् किमर्थं तत् किमर्थं व्ययः भवति इट्स अ वेस्ट ऑफ मनी एवं किन्तु तेन व्याजेन बहूनाम् उपयोगः अपि भवति उद्योगावकाशः अपि भवति शंकरी भगिनी वदति भारतीयानाम् उत्सवाः समाजस्य सर्वजीविकानां पोषणं कुर्वन्ति इति अस्तु पति संबोधनम् आर्यपुत्र इति भवति खलु तस्य आर्य इति श्वशुरस्य विषये सः आर्य इत्युक्ते वेरी कल्चर्ड पर्सन तस्य पुत्रः एषः इति तथा स्नुषायाः अपि पुत्रवधू इत्यपि अस्ति अतः एतादृश पदानि तेषु दिनेषु how they used to treat the daughter-in-law or the daughter-in-law how she used to treat
the father-in-law. एवं सर्वं भवन्ति एतादृश. कोऽपि सिद्धः अस्ति वा वक्तुं? किञ्चित् लक्ष्मी गोपीनाथ अस्ति खलु? अस्मि. एकक्षणं वदामि वा? मुखं तद् एतत् कर्तुं शक्यते वा? किमपि दर्शयितुं शक्यते वा? अहं किमपि न कर्तुं शक्यते अत्र. एवं वा? पश्यामि एकक्षणम्. अत्र आडियो एव म्यूट् वा अन्म्यूट् कर्तुं शक्यते, वीडियो नास्ति. अस्तु, अद्य ममापि तथा एतद् नास्ति अत्र एतादृशेषु विषयेषु. ध्वनिः तु श्रूयते. अस्तु, भवत्याः परिचयम् उक्त्वा वदतु. अस्तु अस्तु. नमः सर्वेभ्यः. My name is Lakshmi. I'm my friend and my guru Srimati Shobha asked me to say a few words. First of all, I'm a Sanskrit premi. I love Sanskrit. Sanskrit is the pride of our country, and the great poet Kalidasa was Kavikula Guru, a genius in Sanskrit literature. Classicism in Sanskrit literature has reached its zenith in Kalidasa's kavyas. Romanticism and realism must have gone hand in hand in his time. Kalidasa has soared above all in his description, ideas, and finesse in handling the characters and practicing love and compassion. It's not an exaggeration when I say that Srimati Shobha lives the part and makes every moment enjoyable. Her narration is a work of art. Her passion for the language, her creativity or creative imagination, and she will not compromise on anything. Her narration is simple, yet to the point and precise. I thank Vyoma Samskrita Pathashala for giving all of us this lovely opportunity to enjoy the beautiful work of Kalidasa through Srimati Shobha. Dhanyavadaha. Dhanyavadaha Lakshmi. Kanchana Bhagini. Anyadekam, it is not just, I am not asking everybody to केवलं मम प्रशंसा इति अन्य कृपया तथा न चिन्तयन्तु. केवलम् अत्र किं पठने पाठने एतद् उभयोः एतद् भवेत्. without that no learning can happen. So I just want to experience that. सुधा अन्य एतद् तदेव अत्र
I'm not very good at all this. I'm trying. Raise hand इति अस्ति. कस्य इति न ज्ञायते मम. अस्तु. सुधा अन्म्यूट् कृत्वा वदतु. सुधा भगिनी अस्ति वा? अनन्तरं काञ्चन वा वक्तुम् अर्हति. हरि ओम्. हरि ओम्. श्रूयते भगिनी, श्रूयते. सर्वेभ्यो नमः. अहं सुधा संस्कृतविद्यार्थिनी अस्मि इति बहु सन्तुष्टेन वदामि. प्रप्रथमतः मम धन्यवादान् व्योमा संस्थां प्रति व्याहरामि. एते बहु उत्तमकार्यक्रमान् कृत्वा वेबिनार् द्वारा सुगमरीत्या सर्वान् अपि वीक्षणार्थम् अवकाशं दत्तवन्तः. अहं तु मालविकाग्निमित्रम् एवञ्च अन्यकार्यक्रमान् अपि वीक्षणं करोमि. एतेषां पाठ्यक्रमः तु अत्यद्भुतं. निस्वार्थतया प्रतिफलापेक्षणं त्यक्त्वा प्रवर्तमाना एता संस्था केवलं मम न सर्वेषामपि गौरवप्रायः. मम सदृशी जनाः व्योमा संस्थायाः उपयोगं कुर्वन्ति. एषा संस्था इतोपि अभिवृद्धिं प्राप्य प्रपञ्चाद्यन्त प्रसिद्धिं प्राप्नोतु इति मम आशयः. अस्तु, अधुना वयं मालविकाग्निमित्रं प्रति गच्छामः. मालविकाग्निमित्रस्य निर्वहणं श्रीमती शोभा वासुकी महोदया करोति इति सर्वे जानन्ति एव. सा तु सहृदयानां न श्रूयते भगिनी, मध्ये त्रुटिः जाता. इदानीं श्रूयते. अस्तु, अधुना वयं मालविकाग्निमित्रं प्रति गच्छामः. मालविकाग्निमित्रस्य निर्वहणं श्रीमती शोभा वासुकी महोदया करोति इति सर्वे जानाति एव. सा तु सहृदयानाम् अत्यद्भुतरीत्या पात्रं विचारान् स्वयमेव अनुभूय पाठयति. किंचित कन्नडमपि वदामि. ಅವರು ಎಷ್ಟು ಅಚ್ಚುಕಟ್ಟಾಗಿ ನಿರ್ವಹಿಸಿದ್ದಾರೆ ಎಂದರೆ ಅವರು ಅದರಲ್ಲೇ ಮುಳುಗಿ ಸಹೃದಯರನ್ನು ಅದರಲ್ಲೇ ತೇಲಿಸಿ ಮುಳುಗಿಸುತ್ತಿದ್ದಾರೆ ಎಂದರೆ ತಪ್ಪಾಗಲಾರದು. ಶೋಭಾ ಭಗಿನಿ ತತ್ರೈವ ನಿಮಗ್ನಂ ಭೂತ್ವಾ ಸಹೃದಯಾನಾಂ ಅಪಿ ನಿಮಗ್ನಂ ಕೃತ್ವಾ ಪ್ಲವನಂ ಕರೋತಿ ಇತಿ वदामि चेत् अत्र किमपि दोषया न भवेत्. मज्जनमपि प्लवनमपि उभावपि करोमि वा? आं भगिनि, सत्यम्. अत्र युवकयुवतीनां तु एतत् व्यभिचारभावः इति मम चिन्तनं. किमर्थम् इत्युक्ते स्वतः नायकं नायिका पात्रम् अनुभूय कल्पनालोके आनंदेन विहरन्ति इति मम चिन्तनम्.
अस्तु सर्वे अपि सोमवासरः तथा बुधवासरः कदा आगच्छति इति प्रतीक्षमाणाः भवन्तः वयं केचन दिनद्येव अस्य पाठस्य अन्त्यः भवेत् इति खेदकरः विषयः। संस्कृतभाषया कालिदासेन विरचित मालविकाग्निमित्रं शोभावासुकी महोदया पाठितवती अपि पाठयति। सुगमरीत्या वेबिनार् द्वारा सर्वेषाम् अपि वीक्षणार्थम् अवकाशं कृतवन्तः व्योमा संस्थां प्रति बहु धन्यवादः। एवञ्च उत्तमरीत्या शोभावासुकी महोदय एतेषां प्रति अपि अनन्तानन्त धन्यवादं समर्पयामि। धन्यवादाः भगिनी। अन्यः कोऽपि वक्तुम् इच्छति वा? काञ्चना इति आसीत्। दोषाः भवन्ति महोदय, क्षम्यताम्। न तत्र चिन्ता नास्ति, अहमपि करोमि। दोषं कः परिपूर्णः भवति तथा नास्ति। अनन्तरं केवलेन संस्कृतेन एव वक्तव्यम् इत्यपि नियमः नास्ति। यतः कदाचित् यद्यपि संस्कृतं जानन्ति तथा वक्तुं केनापि वक्तुं किञ्चित् तदा भीतिः भवति, नो चेत् तादृश संकोचः भवति। अतः तथा न चिन्तयन्तु। यदि अन्यासु भाषासु अन्यस्यां भाषायां भवन्तः वक्तुम् इच्छन्ति यत् सर्वैः अवगम्यते तदेव। छात्रा अस्मि किल, अतः एव प्रयत्नं कृतवती। न उत्तमः प्रयत्नः, धन्यवादाः। धन्यवादः। एकक्षणम्, अरुण् कुलकर्णी वा? बी अरुण् कुलकर्णी इति वा? अरुण् कुमार इति अस्ति। क्षम्यताम्, अरुण् कुलकर्णी। अहम् एतत् अलो टु टाक् इति कृतवती। वक्तुम् इच्छति वा महोदय? अरुण् कुलकर्णी महोदय अस्ति वा? न ज्ञायते। यदि वक्तुम् इच्छति अन्म्यूट् कृत्वा वदतु महोदय। अस्तु, अग्रिम एतन्मध्ये किञ्चित् पूर्वमेव यदि सूच्यते चेत् अहम् अत्र सिद्धा भवामि। समयस्यापि एतद् एवं सार्थकरीत्या वयं कुर्मः इति। महोदय वक्तुम् इच्छति वा? अरुण् कुलकर्णी महोदय, अहं तु अत्र अलो टु टाक् इति कृतवती। अट्लाण्टातः इति वदति, हैंड राइज इति आसीत्। वक्तुम् इच्छति चेत् कृपया वदतु महोदय। न श्रूयते। कोऽपि पृच्छति? राजसूया इज डिफरेंट। राजसूया, Vajapaya, all these are different yajnas. Among them, Ashwamedha is supposed to be the most that requires lot of spending, lot of even the king has to be very, very capable of doing this. Riti Bhagini vadati. Kinchit.
एकक्षणं किन्तु शीघ्रं कर्तुम् अहं न प्रभवामि, सा एव समस्या मम। एकक्षणं। Ariti Bhagini, I have made you. Oh, You can speak. thank you. Now. Okay, thank you. Sarvebhyo, afternoon. I've forgotten, I'm sorry. 3 years ago, I started learning Sanskrit, so I'm in baby class, kindergarten. But Shobha Bhagini has opened the window, and I have done the equivalent of an Olympic high jump to reach to Kalidas, who I have always admired. I was curious about, and I never dared think I'd ever understand one word, but her beautiful enunciation, clarity of descriptions has opened so many windows in my mind. It has been a most wonderful experience. I really love every Monday, every afternoon, and Wednesday afternoon. I have not missed a single lesson. And it's fantastic. It really is. I'm a botanist, plant biochemist, and the science, the astrology, astronomy, old geography, plant biology, even biopsychology, all these were obviously so beautifully written by Kalidasa and explained in those days. I mean, before any of the Greek and Roman civilization came to light. And it's just amazing, most beautiful experience. Thank you very, very much, you and Vyoma. And I'm sure you have touched everybody's heart like you have touched mine. Thank you very much indeed. Time goes on, so I shall leave somebody else to speak. Thank you very much for giving me the opportunity. धन्यवादाः हरेति भगिनी। एषा भगिनी तु लण्डन् नगरे अस्ति, and she sends every class whenever there is some important conversation of Vidushaka talking about that Sidupano, that sugar, effect of sugar. Very the way she has taken this Malavikagni, this makes my work more serious. So your feedback definitely makes my day, and I try to do my best, because you are giving such a beautiful this thing feedbacks, and you are such a scholar. Yeshatu tadeva learning, teaching is learning. Bahu धन्यवादाः हरेति भगिनी। Thank you very much too. Thank you. अस्तु, अद्य समयः समाप्तः। अग्रिम पुनः सोमवासरे अहमपि किञ्चित् एतत् शीघ्रं करोमि। तदा अन्तिम 15 निमेषाः चतुर्णाम् अथवा 5 जनानाम् अवकाशं निश्चयेन दद्मः। तद् किञ्चित् भिन्नता भवति अत्रापि। अस्तु, ऐक्यमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। धन्यवादाः। शुभरात्रिः। सोमवासरे पुनः 6:30 मिलामः। ये वक्तुं सिद्धा 5 जनानाम् अवकाशः दीयते प्रति कक्षानन्तरं। केवल संस्कृतभाषया एव वक्तव्यमिति नियमः नास्ति। कृपया तथा न चिन्तयन्तु। यदि वदन्ति महान् सन्तोषः, यदि न वदन्ति चेदपि सन्तोषः एव। अतः कृपया भवतां मनसि एतत् किमपि एतत् करणीयम् आसीत्। It need not be just to praise the webinar, Vyoma or me. If there is any labs from our side, even that you can, without any hesitation, you can please suggest whatever is possible, feasible. We will definitely try to do it. सर्वेषां धन्यवादः। सर्वेभ्यः नमांसि। मिलामः। शुभरात्रिः।